हृदयकमलमध्ये राजितं निर्विकल्पम् सदसदखिलभेदातीतमेकस्वरूपम् प्रकृतिविकृतिशून्यम् नित्यमानन्दरूपम् प्रकृतिविकृतिशून्यम् नित्यमानन्दरूपम् विमलपरमहंसम् रामकृष्णं भजामः विमलपरमहंसं रामकृष्णं भजामः सप्तचत्वारिंशः अध्यायः प्रह्लादचरित्रनाटकवीक्षणम् चतुरशीत्युत्तर अष्टादशशततमवर्षस्य डिसेम्बर् मासस्य चतुर्दशः दिनाङ्कः माघकृष्णद्वादशी भानुवासरः श्रीरामकृष्णपरमहंसः प्रह्लादचरित्रनामकनाटकं द्रष्टुं कल्कत्तायां बीडन् स्ट्रीट् नामकस्थले विद्यमानं स्टार् थियेटर् आगतवान् अस्ति तेन साकं मास्टर् बाबुरामनारायणप्रभृतयः आगताः सन्ति थियेटर्मध्ये अतीवप्रकाशयुतदीपाः स्थापिताः सन्ति नाटकम् इतोपि न प्रारब्धम् परमहंसः एकस्मिन् बाक्स् मध्ये, एकस्मिन बाक्स मध्ये उपविश्य गिरीशचन्द्रघोषेण साकं संलपन्नस्ति श्रीरामकृष्णः हसन् साधु त्वं सर्वाणि नाटकानि अतीव सम्यक् रचितवानसि आन्तर्ये भक्तिः न भवति चेत् कोपि भगवत्सम्बद्धं निरूपयितुं न शक्नोति अनुभूतिः आवश्यकी नवबृन्दावनम् इति नाटकं द्रष्टुं कदाचित् अहं केशवसेनस्य गृहं गतवान् आसम् तत्र अष्टशतमासिकवेतनलब्धारं कमपि डेप्यूटी मेजिस्ट्रेटम् अपश्यम् बहवः सः महान् पण्डितः इति उक्तवन्तः किन्तु सः स्वस्य एकं बालकम् आनीय वृथा तस्य कृते चिन्तामग्नः आसीत् सः बालकः कुत्र उपविशेत् कुत्र उपविशति चेत् नाटकं सम्यक् द्रष्टुं शक्नोति इत्यस्य चिन्ता एव तस्य स्टेज् मध्ये प्रचलत् भ्याहा भगवद् विषये अवधानमेव न दत्तवान् सहः बालकः सर्वदा पृच्छति स्म तातर् ये तत्किं इति सहः तस्य बालकस्य सांत्वने एव निरतः आसीत् तस्य पुस्तकपांडित्यमस्ति किन्तु तत् पाण्डित्यं तस्य आचरणे नास्ति गिरीशः तावत् थियेटर् सर्वं मह्यं किमर्थम् इति भावयन्नस्मि श्रीरामकृष्णः तथा मा चिन्तय तथ तस्मात् लोकशिक्षणं भवदस्ति